प्रथमस्तु महाज्वालो द्वितीयस्तु नृकेसरी वज्रनखस्तृतीयस्तु चतुर्थस्तु विदारणः सिंहास्य पञ्चमम् चैव षष्ठः कश्यपनन्दनः सप्तमम् दैत्यहन्ता च अष्टमम् देववल्लभः नवमम् प्रह्लादवरदः दशमम् नागहस्तकः एकादशम् महारौद्रः द्वादशम् करुणानिधिः एतद्द्वादश नामानि नृसिंहस्य महात्मनः मन्त्रराजम् तु विख्यातम् सर्वपापहरम् शुभम् क्षयापस्मारकुष्ठादि तापज्वरनिवारणम् राजद्वारे पथे घोरे सङ्ग्रामेषु वनान्तरे।